उत्तिष्ठ नित्यसम्बुद्धसंकृतेभ्योः सनातनः पूर्वा सन्ध्या त्वदार्भायै प्रसाद्यति नभोऽङ्गणम् उत्तिष्ठोत्तिष्ठ गायत्रीः मातृपोतमनस्थिता स्रष्टा भर्तास्यनेकेषां विश्वेषां स्त्वान्विलोकय पुत्राः पञ्चर्षयस्तेद्य नमस्कारपुरःसराः उपासते विनीतास्त्वां त्वत्स्तोत्रविकसन्मुखाः तमः प्रगाढे ग्रहतारकादीन् उडूनि चित्रभ्रमशीलवन्ति महोमयान्यासृजतः समस्त विश्वस्य गुप्त्यै तव सुप्रभातं ग्रहानवद्वादशराशि मध्ये चरन्ति तत्तत्फलदानशीलाः अनादितस्त्वत्समयेन बद्धाः श्रीविश्वकर्मन् तव सुप्रभातं रात्रिं दिवं पक्षवतो हि मासान् ऋतुंस्तथा द्वे विश्वेयने च संवत्सरं सृषवते नमस्ते भो विश्वकर्मन् तव सुप्रभातम् अक्षं ध्रुवन्नभसि मेरुधराग्रभागे ज्योतिंषितान्यगणितानि विधाय चक्रं रात्रिं दिवात्मकभुवे मुहुरेकवारम् आवत्सरं भ्रमयतस्तव सुप्रभातं भूतात्मकं जगदिदं परमाणुमूलं सोणुः समस्तहरणाय च सर्वधालम् एकत्र चदृशविभिन्नगुणप्रदातुः भूतात्मनो भगवतस्तव सुप्रभातं शिल्पादृते ज्वलति नो मिहिरश्च वह्निः शिल्पादृते वहति नो सलिलं च वायुः शिल्पादृते भवति नो धरणिश्च खञ्च शिल्पात्मनो भगवतस्तव सुप्रभातं दृष्टोऽयमद्य विदुषा तव पादयेम सोऽत्राधुवाप्यगणनीय विचित्रशक्तिः कस्त्वाधिगच्छति सहस्रशिरोक्षिपादं विश्वात्मनो भगवतस्तव सुप्रभातं ऋग्भङ्गिरो भृगुमुखा गुरवः पुराणाः शिल्पर्षयो भवति पोतमनांसि कृत्वा मन्दाकिनी पयसि हैमसरोजमर्घ्यं हंसायते प्रदतते तव सुप्रभातम्।